Namaste, everybody. Everyone, today I am going to chant Meenakshi Pancharatna. Udyat Bhanu Sahasrakoti Sadrisham Keyuraharo Bhimboshtim Smitadanta Pankajaruchiram पीताभरालङ्कृतां विष्णुब्रह्मसुरेन्द्र पूजितपदां तत्त्वस्वरूपां शिवां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारान्निधिम् आहारलसत्किरीटरुचिरां पूर्णेन्दुवक्त्रप्रभां शिञ्जन्नो पुरकिङ्किणीमणिधरां पद्मप्रभाभासुरां सर्वाभीष्टफलप्रदां गिरिसुतां वाणीयमां सेवितां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारान्निधिम् श्रीविद्याशिववामभागनिलयां ह्रीङ्कारमन्त्रोज्ज्वलां श्रीशक्राङ्कितबिन्दुमध्यवसतिं श्रीमत्सभानायिकां श्रीमच्छण्मुखविघ्नराजजननीं श्रीमज्जगन्मोहिनीं मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारान्निधिम् श्रीमत्सुन्दरनायिकां भयहरां नानार्थसिद्धिप्रदां श्यामां भां कमलासनार्चितपदां नारायणेशानुजां वीणावेणुमृदङ्गवाद्यरसिकां नानार्थसिद्धिप्रदां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारान्निधिं नानायोगिमुनीन्द्रनिन्दवसतिं नानादसिद्धिप्रदां नानापुष्पविराजितां ध्रियुगणां नारायणेनार्चितां नादब्रह्ममयीं परात्परां ज्ञानार्थसिद्धिप्रदां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारान्निधिम् इति श्री मीनाक्षी पंचरत्न संपूर्णम्।